ओम श्री गणेशाय नमः। अथ नागस्तोत्रम्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कारकोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वत येषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ओम श्री नागेश्वराय नमः। श्री नागेश्वर स्तुतिः। ओम यो देवः सर्वभूतानां आत्मा आराध्य एव च गुणातीतो गुणात्मा च समे नागः प्रसीदतु। हृदयस्थोऽपि दूरस्थः मायावी सर्वदेहिनां योगिनां चित्तगम्यस्तु समे नागः प्रसीदतु। सहस्रशीर्षः सर्वात्मा सर्वाधारः परः शिवः महाविशस्य जनकः समे नागः प्रसीदतु। काद्रवेयो महासत्त्वः कालकूटमुखाम्बुजः सर्वाभीष्टप्रदो देवः समे नागः प्रसीदतु। पातालनिलयो देवः पद्मनाभसुखप्रदः सर्वाभीष्टप्रदो यस्तु समे नागः प्रसीदतु। नागनारीरतो दक्षो नारदादिषु पूजितः सर्वारिष्टहरो यस्तु समे नागः प्रसीदतु। प्रदाकुदेवः सर्वात्मा सर्वशास्त्रार्थपारगः प्रारब्धपापहन्ता च समे नागः प्रसीदतु। लक्ष्मीपतेः सपर्यङ्कः शम्भो सर्वाङ्गभूषणः यो देवः पुत्रदो नित्यं समे नागः प्रसीदतु। फणिसः परमोदारः शापपापनिवारकः सर्वपापहरो यस्तु समे नागः प्रसीदतु। सर्वमङ्गलदो नित्यं सुखदो भुजगेश्वरः
यशः कीर्तिं च विपुलां श्रियामायुः प्रयच्छतु। मनोवाकायजनितं जन्म जन्मान्तरार्जितं यत्पापं नागदेवेश विलयं यातु सम्प्रति। निरोगं देहपुष्टिं च सर्ववश्यं धनागमं पशुधान्याभिवृद्धिं च यशोवृद्धिं च शाश्वतं। परवाकस्तम्भिनी विद्यां वाग्मित्वं सूक्ष्मबुद्धितां पुत्रं वंशकरं श्रेष्ठं देहि मे भक्तवत्सल। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कारकोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वत येषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ॐ श्रीनागेश्वराय नमः। श्रीनागेश्वरस्तुतिः। ॐ यो देवः सर्वभूतानाम् आत्मा आराध्य एव च गुणातीतो गुणात्मा च समे नागः प्रसीदतु। हृदयस्थोऽपि दूरस्थः मायावी सर्वदेहिनां योगिनां चित्तगम्यस्तु समे नागः प्रसीदतु। सहस्रशीर्षः सर्वात्मा सर्वाधारः परः शिवः महाविशस्य जनकः समे नागः प्रसीदतु। काद्रवेयो महासत्त्वः कालकूटमुखाम्बुजः सर्वाभीष्टप्रदो देवः समे नागः प्रसीदतु। पातालनिलयो देवः पद्मनाभसुखप्रदः सर्वाभीष्टप्रदो यस्तु समे नागः प्रसीदतु। नागनारीरतो दक्षो नारदादिषु पूजितः सर्वारिष्टहरो यस्तु समे नागः प्रसीदतु। प्रदाकुदेवः सर्वात्मा सर्वशास्त्रार्थपारगः
प्रारब्धपापहन्ता च समे नागः प्रसीदतु। लक्ष्मीपतेः सपर्यङ्कः शम्भो सर्वाङ्गभूषणः यो देवः पुत्रदो नित्यं समे नागः प्रसीदतु। फणिसः परमोदारः शापपापनिवारकः सर्वपापहरो यस्तु समे नागः प्रसीदतु। सर्वमङ्गलदो नित्यं सुखदो भुजगेश्वरः यशः कीर्तिं च विपुलां श्रियामायुः प्रयच्छतु। मनोवाकायजनितं जन्म जन्मान्तरार्जितं यत्पापं नागदेवेश विलयं यातु सम्प्रति। निरोगं देहपुष्टिं च सर्ववश्यं धनागमं पशुधान्याभिवृद्धिं च यशोवृद्धिं च शाश्वतं। परवाकस्तम्भिनी विद्यां वाग्मित्वं सूक्ष्मबुद्धितां पुत्रं वंशकरं श्रेष्ठं देहि मे भक्तवत्सल। इति श्री नागराज नागेश्वर स्तुतिः। ओम श्री नागेश्वराय नमः।